घोरं वीरं महाविष्णुं ज्वलन्तं सर्वतो मुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं वृत्तोत्फुल्ल विशालाक्षं विपक्षक्षयदीक्षितं निनादत्रस्त विश्वाण्डं विष्णुं उग्रं नमाम्यहं सर्वैरवद्यतां प्राप्तं सबलोघं दिते सुतं नखाग्रैः सकली चक्रे यस्तं वीरं नमाम्यहं पातावष्टब्ध पातालं मूर्धाविष्टत्रिविष्टपं भुज प्रविष्टाष्टदिशं महाविष्णुं नमाम्यहं ज्योतिं शिर्केन्द्रु नक्षत्र ज्वलनाधीन्यनुक्रमात् ज्वलन्ति तेजसायस्य तं ज्वलन्तं नमाम्यहं सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा जानाति यो नमाम्याद्यं तमहं सर्वतो मुखम् सिंहवच्चैव रूपं यस्य महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहं यन्नामस्मरणाद्भीताः भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहं सर्वोपियं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यहं साक्षात् स्वकाले संप्राप्यं मृत्युं शत्रुगणानपि भक्तानां नाशयेद्यस्तु मृत्युमृत्युं नमाम्यहं नमस्कारात्मकं यस्मै विधायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामान् अश्नुते तं नमाम्यहं दासभूतास्वतः सर्वे यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहं शङ्करेणादरात् प्रोक्तम् पदानां तत्त्वनिर्णयं त्रिसन्ध्यं यः पठेत् तस्य